स्थैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं वासवी कन्यका परमेश्वरी देवी देवता अनुग्रह कटाक्ष सिद्ध्यर्थं इष्ट देवता कुल देवता आराध्य देवता अनुग्रह कटाक्ष सिद्ध्यर्थं धन कनक वस्तु वाहन सकल ऐश्वर्य समृद्ध्यर्थं मम गृहे वीरलक्ष्मी विजयलक्ष्मी बाललक्ष्मी अन्नलक्ष्मी अमृतलक्ष्मी स्वर्णलक्ष्मी धैर्यलक्ष्मी सरस्वती लक्ष्मी अनुग्रह कटाक्ष सिद्ध्यर्थं वासवी जयंती पर्वदिवस प्रातः काल वासवी कन्यका परमेश्वरी पंचामृत अभिषेक अष्टोत्तर नामार्चन पूजांच आचार्य मुखेन करिष्ये गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। మీ ఇంటి దేవుణ్ణి ప్రార్థన చేసుకోండి, మీ ఇష్ట దేవుణ్ణి ప్రార్థన చేసుకోండి, మీ కులదేవుణ్ణి ప్రార్థన చేసుకోండి, మీ ఇంట్లో పెద్దవాళ్ళందరినీ ప్రార్థన చేసుకోండి. ప్రార్థన చేసుకొని ఆ అక్షతలు మహాగణపతి దగ్గర వేసేయండి. ఒక ఫ్లవరు అక్షతలు తీసుకోండి, మహాగణపతిని ప్రార్థన చేసుకోండి. ఓం నమో వ్రాతపదయే నమో గణపతయే నమః ప్రమథపదయే నమస్తే స్థులంబోదరాయ ఏకదంతాయ విఘ్నవినాశినే శుభసుతాయ శ్రీవరదమూర్తయే నమో నమః. విశసే గణపతే గణేశత్వామాఘృవిప్రథమం కవీనాం నృతే త్వక్రేతే కించనారే మహామర్గం భగవన్ చిత్రపంచ అవిజ్ఞానా భగవన్నాదమానాంసకే బోధపదపదేశకే నాం రణం ప్రదేరణగత్సత్య సుష్మా భక్తజితాభరారాయ అస్మానే एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तेः प्रचोदयात्। अधिदेवता प्रत्ययदेवता सहिताय सांगं सायुधं समाहनं सपत्नी सपुत्र सपरिवार समेतस्य ओम भूः भुवः स्वः भूर्भुवः स्वः महागणपतिं आवाहयामि स्थापयामि पूजयामि अभिमुखीकरोमि। महागणपति దగ్గర వేసి దండం పెట్టుకోండి. అక్షతలు తీసుకోండి. వాసవి వారికి వేయండి. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆసనం సమర్పయామి రత్నసింహాసనం సమర్పయామి. ఉద్ధరణితో నీళ్లు తీసుకోండి. వాసవి వారికి చూపించేసి వదిలేయండి. హస్తయోః అర్ఘ్యమర్ఘ్యం సమర్పయామి पादयोः पाद्यं पाद्यं समर्पयामि मुखे आचमनीयं आचमनीयं समर्पयामि. वासवे वारपై వేసి స్నానం సమర్పయామి. అందరూ ఇప్పుడు అభిషేకం చేసుకోవాలి. ఓం వాసవి దేవి నమః, ఓం వాసవి దేవి నమః. అసలు చాటింగ్ చేస్తూ ఉండాలి, మీరు అభిషేకం చేస్తూ ఉండాలి. అక్కడ ओम भोहिष्ठावयो भवस्थानमूर्जे दधादन महेरणाय शक्यसे योमश्वधमोरसस्तस्य भारे देहनः वषदेव मातरः तस्मा अरङ्गमापवाय सक्षयाय चिन्वथ आपोचनेथाचनः शुद्धोदकस्नानं समर्पयामि. ओम माप्याय सुसमेतिते विश्वदस्सोपपुष्ट्यं भवावाचस्य सङ्गते क्षीरेण स्रवयामि. तथिक्राम्नाकारशं जिष्णारश्वस्य वाजिनः सुरभिनामकाकरदप्रणआयोगं शिदार्शते तद्ध्रास्त्रवयामि. शुक्रमसि ज्योतिरसि तेजोसि देवो वस्वितोत्तनात्मच्छित्रेण पवित्रेण असः सूर्यस्य रश्मिभिः आज्येन स्त्रवयामि. मधुवादारुताय देवधक्षरन्ति सिन्धवः
माथेर्न सन्तोषदेः मधुरक्तमदोषसपदपत्पार्थिवकं व्रजः मधत्यो नस्तु नप्तिदाः मधुमान्ना वनस्पतिर्मधुमागमस्तु सूर्याः माध्ये गावो भवन्तु नः मधुना स्नपयामे स्वादुपमस्पतिभ्याय जन्मने स्वादुमित्राय सुहवीतनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागमदाभ्यः शर्करया स्नपयामे याः फलनिर्याबलाः पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसोदास्तानामञ्चत्वकं हसः फलोदकस्नानं समर्पयामि वासवे कन्यका परमेश्वरी देवी देवताभ्यो नमो नमः शुद्धोदकस्नानं समर्पयामि ॐ शञ्च मे मयश्च मे प्रियञ्च मे न कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्था च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुदञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषाच मे सुधिरञ्च मे ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवतो वैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यावतते नमः यादैष शिवतमा शिवं बभवते धनः शिवाशरव्यायादवदयानो रुद्रमणया यादे रुद्रशिवातनोरघोरापावकाशिनी दयानस्तनवाशन्दमया गिरिशन्ताभिषाकशीः यामशङ्करिशन्तहस्तेव परिशस्तवे शिवाङ्गिरित्रताङ्कुरुमाहिगंसे पुरुषं जगते शिवेन वचसा त्वा गिरिशाच्छावदावसि यथा नः सर्वपञ्चगतयक्ष्मकं सुमनासते अद्धमवजति वक्ता प्रथमोदयेभ्याभिषके अहेकश्च सर्वाण्यम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणबुधबभ्रस्तु मङ्गलः ये चेमागं रुद्राभितो दक्षिषिता सहस्रशो वैशाखं हेडयीमहे असव्यो वसर्पति नीलग्रीवो विरोहितः उदयनं गोपादृशन्नुदृशन्नुतहार्यः उदयनं विश्वाभूतानि सदुष्टो वृणयादनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे अथो ये अस्मत्पारहन्तेभ्यो करन्नमः प्रपञ्चधन्वनस्त्वमुभयोरार्तियोर्चा याश्च देहस्ते शवपरादावगवो भव आवाचाद्यधनुस्त्वं सहस्राक्षिषते शिधे निषेर्षशल्यानां मुखाशिवो न सुमना भव विद्यन्धरस्सवर्तिनो विशल्यो बाणभागम् उता अनेशन्नस्य शवाभरस्य विशङ्कतिः यादेः दर्पेषष्टमहस्ते बभोवते धनुः तयास्मान् विश्वदस्वमयक्ष्मया परिभुजा नमस्ते अस्वायुधायानातदाय धृष्टवे उभाभ्यामुतते नमो बाहुभ्यान्तमधन्वने परिते धन्वनो हेतरस्मान् प्रणक्तु विश्वतः अथो यकिषुदिस्तवारे अस्मन्निधेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्यपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमस्तस्मिन्नराय श्रीपदेवधीनां पतये नमो नमः वाभ्रवशाय विद्याधनेन्द्राणां पतये नमो नमो हरिकेशाय उपवीतने पुष्टानां पतये नमो नमो भवस्य हेत्ते जगदां पतये नमो नमो रुद्राय तथा विनयक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमो भवन्तये वारवस्ताय औषधीनां पतये नमो नमो वृक्षेत्रोषाय कृङ्गयते पत्नीनां पतये नमो नमः कृत्स्नवीदाय धावते सत्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः चकुभाय निषङ्गिने स्तेनानां पतये नमो नमः निषङ्गिणाय श्रीमदेवस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघागं सद्भ्योविष्टदां पतये नमो नमो सिमद्भो नक्तञ्जरद्भप्रकन्तानां पतये नमो नमो विष्णेशने गिरिचराय कुरुञ्चानां पतये नमो नमो वैशमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भो विसिद्धद्भ्यश्च वो नमो नमो अस्यद्भो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो
जाग्रद्भ्यश्च नमो नमस्तिष्ठत्थो धावद्भ्यश्च नमो नमस्तभाभ्यश्च भावदिभ्यश्च नमो नमः अश्वपदिभ्यश्च नमः नम आव्याधिनेभ्यो विविद्धन्तीभ्यश्च नमो नमः पुगणाभ्यस्त्रिकंहरेभ्यश्च नमो नमः कृत्सेभ्यो कृत्सपदिभ्यश्च नमो नमः प्रातेभ्यो प्रातपदिभ्यश्च नमो नमः गणेभ्यो गणपतिभ्यश्च नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च नमो नमः ऋषिभ्यो ऋषेभ्यश्च नमो नमः ऋषेभ्यो ऋषपतिभ्यश्च नमो नमः सेनाभ्यः सेनानिभ्यश्च नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च नमो नमस्तक्षभ्यो वत्सकारेभ्यश्च नमो नमः कुलारेभ्यः कर्मारेभ्यश्च नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च नमो नमः शिखुद्धादेभ्यश्च नमो नमः मृगयेभ्यश्च नमो नमः श्वभ्यश्च नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्तिने च कृत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिष्ठाय च नमो वेषष्टमाय च शुभदे च नमो कृत्वाय च वराय च नमो बृहदे च वरयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च शीघ्राय च नमः पूर्त्याय च अस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च वल्भाय च नमः जघन्याय च पुत्र्याय च नमः सौख्याय च प्रसद्याय च नमो याम्याय च चेम्याय च नमः वल्भ्याय च कल्याय च श्लोक्याय च अवसाम्याय च नमो वन्द्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च अचरथाय च नमः शूराय च अवविन्दते च नमः वर्मणे च वरोचने च नमः बिल्वने च वचने च नमः श्रुताय च श्रुतसेनाय च नमो दन्तभ्याय च हनन्याय च नमो दुष्टवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो शङ्किने च शतपदे च नमः तीक्ष्णे च वेदायुधने च नमः स्वायुधाय च सुधर्मने च नमः स्तुत्याय च वध्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च रस्याय च नमो नात्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः यित्र्याय च दप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर ओम हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च गुणाय च नमः शङ्गाय च पशुपतये च नमः पुत्राय च भीमाय च नमः अग्रे वधाय च दूरे वधाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यः हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः तीर्थाय च कुल्याय च नमः वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आधार्याय च लाज्याय च नमः शिष्याय च वेद्याय च नमः सिकत्याय च प्रभाष्याय च नामाय रिण्याय च प्रबद्धाय च नमः किंशिराय च क्षेणाय च नमः कवर्तिने च पुलस्तये च नमः गोष्ठ्याय च कृत्याय च नमः स्तल्प्याय च गेष्ट्याय च नमः काट्याय च शत्परेष्ठाय च नमः कृतज्ञाय च क्लेश्याय च नमः पाकं सत्याय च रस्याय च नमः शिष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः पूर्व्याय च सूर्व्याय च नमः पर्ण्याय च वर्णशत्याय च नमः उपघ्रमाणाय च भिन्नते च नमः आख्यदते च प्रख्यदते च नमः वक्तिर्केभ्यो देवानागं हृदयेभ्यो नमः विच्छीर्णकेभ्यो नमः विच्छिन्वत्तेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्तेभ्यः द्राभे अन्धसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मानो वा येषां किञ्चनामपदे याते रुद्रशिवादिनो शिवा विश्वाः भेषजी शिवा रुद्रस्थभेषजी दयानां रजीवसे मागं रुद्राय तपसे कवर्तिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्नाद्रं नानारुद्रागनामयस्तुति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्चमनराय चेपिता ततश्चामदमरुद्रप्रणीतौ मानो महान्तमुदमान अर्भकं मानमुक्षन्तमुदमानमुक्षितं मानवधीस्तरं मोदमातरं प्रियामानस्तन्वो रुद्ररीर्षः मानस्तोकेतनये मान आयुषिमानो गोषिमानो अश्वेषवीर्षः वीरान्मानो रुद्रभामितोऽवधीरविश्वन्तो नमसा विधेवते आराध्ये गोक्षमतपूर्षघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नाधिपदेव प्रोक्तदा च नः शर्म यच्छद्विपरः स्तुहि श्रुतङ्गर्तसदश्यमानं प्रजन्नभीमवपहन्तमुग्रं गुडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्वपत्कुसेनाः परिणारुद्रस्य हे निर्वणक्तिपरिद्वेषस्य दुर्मदृगायोः अवस्थिरा भगवद्धस्तनुष्वमेघस्तोकाय तनयाय विडया मीढष्टमशिवतम शिवो नः सुमना भव परमे वृक्षाय धन्निधाय कृत्तिं वसान आचर विनाकं बिभ्रदाकहि विकिरतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुम्येतयोऽन्यमस्मन्निपबन्धुताः
सहस्राणि सहस्रधा वा गुवोस्तव हेतयः तासामीशाना भगवत्पराचीनां खाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याः येषाकं सहस्रयो जने वधन्वान् तन्मसे अस्मिन् महत्तिर्नवे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषावन्नं वातावर्षमिषवस्तेभ्यो दश प्राचीर दश दक्षिणा दश प्रदीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नामृणयन्तु ते यन्विष्पायश्च न वेष्टितं भोजं भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताहादे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताहादे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताहादे यो रुद्रो अग्नव्यो अप्स्यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमष्टहेयस्विषुधन्वाय विश्वस्य क्षेतिवेशितस्य यक्ष्वामहेसौ मनसाय रुद्रन्नमाभिर्देवमसुनन्दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोजं शिवाभिमर्शनः एते सहस्रमयुतं पाशान् मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रो मां शान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो ॐ शान्ति शान्ति शान्तिः ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे दीदिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुमश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तश्च महादेतश्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रश्च मे दक्षश्च मे वरश्च मवोजश्च मे सहश्च म आयुश्च मे जराज म आत्मा च मे तनोश्च मे शर्मज मे वर्मज मे गानि च मे स्थानि च मे परोगंश च मे शरीराणि च मे ज्येष्ठञ्च महाधिपत्यञ्च मे मन्युश्च मे भावश्च मे भच्च मे भच्च मे देवाज मे महिमाज मे वरिमाज मे प्रथिमाज मे भस्माज मे द्राघुजाज मे वृद्धञ्च मे वृत्तिश्च मे सत्कृश्च मे श्रद्धाच मे जगच्च मे धनञ्च मे वशश्च मे स्पृशिश्च मे क्रीडाच मे मोदश्च मे जातञ्च मे नित्यमानञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यञ्च मे सुगञ्च मे सुमधञ्च मरुद्धञ्च मरुद्धिश्च मे कृप्तञ्च मे कृप्तिश्च मे मधुश्च मे सुमधुश्च मे शच्च मे भयश्च मे प्रियञ्च मे न कामश्च मे कामश्च मे सोमनसश्च मे भद्रश्च मे श्रेयश्च मे वस्तश्च मे शश्च मे भगश्च मे द्रवणञ्च मे यन्ताच मे धर्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूच्च मे प्रसोश्च मे सीरञ्च मे रयश्च मर्दञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न वित्तञ्च मे भयञ्च मे सुगञ्च मे शयञ्च मे सूषाच मे सुधिनञ्च मे ऊर्च मे सुमृताच मे भजश्च मे रसश्च मे कृतञ्च मे वधुश्च मे शक्तिश्च मे सपीतिश्च मे कृशिश्च मे वृष्टिश्च मे जयत्रञ्च मावद्भिद्यञ्च मे रयिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कुजवाश्च मे इन्नञ्च मे क्षुश्च मे व्रीहयश्च मे जवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवच्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अश्माच मे मृत्तिकाच मे ग्रयश्च मे पर्वताश्च मे सितदाश्च मे वनस्पतयश्च मे हिरण्यश्च मे यश्च मे शीर्षञ्च मे द्रवश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे वीरुधश्च मवोषधेश्च मे कृष्णपक्षञ्च मे ग्राम्याश्च मे पशुवारण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुश्च मे वसतिश्च मे कर्मच मे शक्तिश्च मे अग्निश्च मे जयमश्च मे दिश्च मे गतिश्च मे अग्निश्च मजिन्द्रश्च मे सोमश्च मजिन्द्रश्च मे सविताच मजिन्द्रश्च मे सरस्वती च मजिन्द्रश्च मे पूषाच मजिन्द्रश्च मे बृहस्पतिश्च मजिन्द्रश्च मे मित्रश्च मजिन्द्रश्च मे वरुणश्च मजिन्द्रश्च मे त्वष्टाच मजिन्द्रश्च मे त्वष्टाच मजिन्द्रश्च मे धाताच मजिन्द्रश्च मे विष्णुश्च मजिन्द्रश्च मे अश्विनौ च मजिन्द्रश्च मे मरुतश्च मजिन्द्रश्च मे विष्णुः च मे देवा इन्द्रश्च मे पृथिवी च मजिन्द्रश्च मे अन्तरिक्षञ्च मजिन्द्रश्च मे द्यौश्च मजिन्द्रश्च मे दिशश्च मजिन्द्रश्च मे मूर्धा च मजिन्द्रश्च मे प्रजापतिश्च मजिन्द्रश्च मे
भागं सुश्च मे रश्मिश्च मे धाभ्यश्च मे धिपतिश्च मो भागं सुश्च मे इन्द्रियावश्च मे इन्द्रवायवश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मध्ये च महाग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्निश्च मे वैश्वदेवश्च मे बृहस्पतियाश्च मे माहेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे वाग्देवतश्च मे हरियोजनश्च मे इधमश्च मे बर्हिश्च मे वेदिश्च मे दृष्टियाश्च मे सितश्च मे जमसाश्च मे ग्रावाणश्च मे स्वरवच्च मे परवाच्च मे धेशवणे च मे द्रोणकलशश्च मे वायव्यान् च मे भूतभृच्च माधवरीयश्च माग्नेयेत्रञ्च मे हविस्थानञ्च मे गृहाश्च मे सरश्च मे प्रोडाशाश्च मे पचदाश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्कुलयोदिश्च मे ज्ञानकल्पन्ताम् वृक्ष मे सामच मे स्तोमश्च मे जुश्च मे दीक्षा च मे तवश्च मे वृतञ्च मे होरात्र्योर्दृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रिवीच मे दित्यवाच मे दित्योही च मे बच्चाविश्च मे बच्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे त्रिजवाच मे त्रिजौही च मे पष्ठवाच मे पष्ठौही च मुक्षा च मे वशा च वर्षवश्च मे वेहश्च मे नट्वाञ्च मे धेनुश्च महाजुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञान् यज्ञेन कल्पताम् एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे षष्ठ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चाभिश्च कृतश्च सुवश्च मूर्धाय विष्णुयश्चान्त्यायश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च ईडादेवहोर्मनर्यज्ञनेर्बृहस्पतिरुत्थामदाने शतंसि षद्विश्वे देवासो उत्तमाच पृथिवीमातर्मामाहिकंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमत्यासकम् शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो न मदन्तु ॐ शान्तिः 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 ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमः मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदय अम्बिकापदय उमापदय वशपदय नमो नमः ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मा तत्त्वं नारायणः परः नारायणपरोऽध्यात्मध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविकुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशकं हृदयं चाप्यथोमुखम् अधोनिष्ट्यावितस्यान्तेनाभ्यापप्रतिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महते सन्ततकं शिलाभिस्तुलं वत्याकोशसन्निभं तस्यान्ते शिशिरकं सूक्ष्मं तस्मिन्
सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोग्रभक्तिवनतिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमदशायीरश्मयस्तस्य सन्तता सन्तापयति स्वन्देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोऽर्थाद्व्यवस्थितः नीलदायदमध्यस्था विद्युल्लेखे बभास्वरा नीवारशूकवत्कर्मी पीताभास्वत्रिणोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिस्सेन्द्रस्तोऽक्षरः परमस्वराट् हृदकं सत्यं परं ब्रह्मा पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगणाक्षरब्दविभवते ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीवरलक्ष्मीश्च प्रसन्न मम सर्वदा मातर्नमामि कमले कमलाय दाक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरीं लक्ष्मी प्रसीद सततं नमतां शरण्ये ॐ हिरण्यवर्णां मरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीं मनवगामिनीः यस्यां हिरण्यं विन्दयं गामश्वं पुरुषाणः अश्वपूर्वां रथमत्यामस्तिनादप्रबोधिनीं श्रियं देवी वपक्वये श्रीर्मा देवीर्तुषदां तां सोऽस्तां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो वक्वये श्रियम् चन्द्रां प्रभासां वशसा ज्वलन्तीं श्रियं लोके देवदुष्टावतारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्याः लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं दधातु मे चिद्विवासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभादिमसमृद्धिं च सर्वान् निर्णतमे ग्रहात् गन्धद्वारान् दुराधर्षां नित्यपुष्टाङ्करेषिणीः ईश्वरेकं सर्वभूतानां तामिह वक्वये श्रियम् श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य महिश्रीश्रयतां विशः कर्तमेन प्रजा भूता मयि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्रीतवसमे गृहे विशदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रायः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीं मनवगामिनीः यस्यां हिरण्यं विन्दयं गामश्वं पुरुषाणहम् अश्वपूर्वां रथमत्यामस्तिनादप्रबोधिनीं श्रियं देवी वपक्वये श्रीर्मा देवीर्तुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो वक्वये श्रियं चन्द्रां प्रभासां वशसा ज्वलन्तीं श्रियं लोके देवदुष्टावतारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्याः लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं दधातु मे चिद्विवासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभादिमसमृद्धिं च सर्वान् निर्णत मे गृहात्
गन्धद्वारान्तुराधर्षां नित्यपुष्टाङ्करेषणेः ईश्वरेकं सर्वभूतानां तामिहो वक्वये श्रियं श्रीर्मे भरतो अलक्ष्मीर्मे नश्यतो मनसः काममाकोतिं वाचः सत्यमशीमहे पशूनां रूपमन्यस्य महिश्रीश्रयतां वशः कर्तमेन प्रजा भूता मयि सम्भव कर्तमान् श्रियं वासय मे कुले मातरं पद्ममालिनीं आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे इच्छते मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रायः कर्णे यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीं मनवगामिनेः यस्यां हिरण्यं प्रभूतं कामो दास्योश्वाहान् विन्देयं पुरुषानहम् पद्मप्रिये पद्मिने पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं वय सन्निधत्वा श्रियै जातश्रिय आनिर्याय श्रियं वयाचनदृभ्यो दधातु श्रियं वसानामृतत्वमाजन् भजन्ति सद्यः समिधा विदद्यौने श्रिय एवैनं दश्रियामा दधाति सत्ततमशामिषक्तत्तं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेदान् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो वासवी महालक्ष्मी प्रचोदयात् ॐ जातवेदसे सुनवामसो ममराते यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवेकं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊर्ज पृथ्वीव कुलानवर्वे भवालोकायतनयाय शिञ्जोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोः अस्माकं बोध्यपिता तनूनाः वृतनाचितकं सह मानवक्रमग्निकं हुवेम परमात्सदस्ताहात् स नः पर्षदति दुर्गाणि विश्वाक्षावद्देवोऽधिदुरितात्यग्निः प्रत्नोषिकमेध्यात्परेषु सनाच्च होदानभ्यश्च सत्सि स्वाञ्चाहात्ने तनुवं विप्रयस्वास्मभ्यश्च सौभगमाजरस्वान् गोभिर्जुष्टमयजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेव नागस्य पृष्ठमपि संवसाना वैष्णवीं लोकैहमादयन्ता ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमां शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्तेवाय त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवद तद्भक्तारमवद अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमां शन्न